इतं वाक्यार्थ विचारः इत्यस्य अंगभूते विषये वृत्ति विभागः इति विषयम् आलम्ब्य अद्याहं स्वकीयं व्याख्यानं प्रस्तौमि। सर्वप्रथमं अस्मिन् कार्यक्रमे महाविद्यालयस्य ये सम्मान्याः प्राचार्याः आचार्य मनोज कुमार महोदयाः ते अभिवाद्यन्ते एवं कार्यक्रमस्य ये संयोजकाः आचार्य शिवानंद शुक्ल महोदयाः अन्ये च ये श्रोतारः माम् इदानीं शृण्वन्ति तान् सर्वान् एकतन्त्रेण अभिवाद्य। मुझे आवाज़ नहीं आ रही है ना? अद्याहं स्वकीयं व्याख्यानं प्रस्तौमि। मान्याः वाक्यार्थ ज्ञानाय पदार्थ ज्ञानम् आवश्यकम्। अतः सर्वप्रथमं वाक्ये यावन्ति पदानि भवन्ति तेषां पदानामपि परस्परं कश्चन सम्बन्धः भवति। तेनैव सम्बन्धेन पदार्थबोधः जायते। पदार्थबोधादनन्तरं वाक्यार्थबोधः जायते। अतः कारिकावल्यामप्युक्तं पदज्ञानं तु करणं द्वारं तत्र पदार्थधी शाब्दबोधः फलं तत्र शक्तिधी सहकारिणी इति। शाब्दबोधरूपं यत् फलं कार्यं तत्र शब्दज्ञानं कारणं भवति। पदार्थ ज्ञानं द्वारम् अर्थात व्यापारो भवति। तेन शाब्दबोधरूपं फलं जन्यते। अतः शाब्दबोधाय वृत्तिज्ञानमप्यावश्यकम्। मंजूषादिग्रन्थेषु वृत्तेः सामान्यं लक्षणम् अनुक्त्वा वृत्तेर्भेदः एव विवेचितो वर्तते। परञ्च यावत् सामान्यं ज्ञानं न स्यात् तावत् विशेष ज्ञानं भवितुं नार्हति। अतः पदपदार्थोभय निरूपित संबंधरूपः यः सा एव वृत्तिरुच्यते। अतः सामान्यतया सर्वजनीनबोधतया तत्र वृत्तेर्लक्षणं तैः प्राथम्येन नोपात्तम्। अपितु तत्र वृत्तेर्भेदमेव तत्र उपात्तो दृश्यते। परञ्च श्रीमता नागेश भट्टेन सिद्धान्तमंजूषायां लघुमंजूषायाञ्च वृत्तिज्ञानं शाब्दबोधाय कारणत्वेन उपात्तं। तत्र तेनोक्तं
तद्धर्मावच्छिन्न विषयक शाब्द बुद्धित्वावच्छिन्नम प्रति तद्धर्मावच्छिन्न निरूपित वृत्ति विशिष्ट ज्ञानम हेतुरिति। अत्र विशेष विशेषण ज्ञान पुरस्सरेण यदि वृत्ति ज्ञानं जायते तदा एव शाब्द बोधा भवितुम् अर्हति इति तेषाम् अभिप्रायः। यथा हि घट पदार्थ ज्ञानाय घटत्व धर्मावच्छिन्न घट विषयक शाब्द बुद्धित्वं प्रति घटत्व धर्मावच्छिन्न घट विषयक शाब्द वृत्ति विशिष्ट ज्ञानमेव हेतुत्वेन कल्प्यते। तेन घटपदेन घटार्थस्यैव बोधः जायते, घटपदेन पटार्थस्य बोधः न भवतीति। किंच यदि विशेष विशेषण से निवेशः लक्षणे न क्रियेत तदा कदाचित् घटपदेन अन्यार्थस्य पटार्थस्यापि प्रतीति भवितुम् अर्हति। तथा मास्तु एतदर्थं तत्र कार्यदले विशेष विशेषणस्य निवेशः कृतो वर्तते। वृत्तिज्ञानम् आवश्यकम्, अतः यस्य पुरुषस्य एतादृशं वृत्तिज्ञानं न स्यात् तस्य पुरुषस्य श्रुतेऽपि शब्दे शाब्दबोधः भवितुं नार्हति। यथा हि देवदत्तः जानाति यत् घटपदस्य कम्बुग्रीवादिमदर्थः, परञ्च देवदत्तेन सशब्दः न श्रुतः, सशब्दः यज्ञदत्तेन घटशब्दः श्रुतः। अतः शब्दः केनाप्यन्येन श्रुतः वृत्तिज्ञानञ्च कस्यचिद् अन्यस्य तदा शाब्दबोधः भवितुं नार्हति। अतः यस्य पुरुषस्य शब्दस्य श्रवणं भवेत् तस्यैव पुरुषस्य यदि वृत्तिज्ञानं स्यात् तदा एव शाब्दबोधः भवितुम् अर्हति। अतएव तत्र लिखितं यत् एतादृशकार्यकारणभाव स्वीकारेणैव अगृहीतवृत्तिकस्य न शाब्दबोधः न चापि विस्मृतवृत्तिकस्य शाब्दबोधः। येन पुरुषेण वृत्तिर्ज्ञानं प्राक् काले आसीत्, परञ्च कालव्यवधानेन इदानीं वृत्तिज्ञानं तेन जनेन पुरुषेण वा विस्मृतं स्यात् तदा इदानीं काले श्रुतेऽपि घटशब्दे तेन तस्य तदर्थबोधः भवितुं नार्हति। अतः वृत्तिज्ञानस्य उद्बुद्धसंस्कारोऽपि तस्मिन् तिष्ठेदिति। किंच वृत्त्या यः पदार्थः तस्यापि ज्ञानम् आवश्यकं भवति। एतेन घटशब्दस्य समवायसम्बन्धेन तदाश्रयत्वेन उपस्थितस्य आकाशस्य घटपदेन शाब्दबोधः भवितुं नार्हति। न वा घटपद उच्चारयितुः देवदत्तस्य घटपदेन ज्ञानं भवितुं नार्हति। अतः घटत्वधर्मावच्छिन्न घटविषयकशाब्दबुद्धित्वावच्छिन्न घटत्वधर्मावच्छिन्न घटविषयकवृत्तिज्ञान विशिष्टज्ञानम् आवश्यकम् इति कार्यकारणभावः तत्र स्वीकृतो वर्तते। इदानीं च चर्चा क्रियते यत् अस्याः वृत्तेः कति भेदाः सन्ति। मान्याः भवद्भिः एतदपि ज्ञातव्यं भवेत् यत् शब्दस्त्रिविधः उच्यते। यथा च वाग्देवतावतारेण मम्मटेनापि तत्र काव्यप्रकाशे उक्तं सद्वाचको लक्षकः व्यञ्जकश्चेति शब्दस्त्रिधा वाचकः लक्षकः
व्यञ्जकः इति भेदेन शब्दस्त्रिविधः उच्यते। एवं च तत्रैव तेनोक्तं वाच्यादयस्तदर्थाः स्युः तात्पर्यार्थोऽपि केषुचित्। एवं च यथा त्रिविधः शब्दः वाचकः लक्षकः व्यञ्जकश्च भवति तथैव अर्थोऽपि त्रिविधः अस्ति। क्रमशः वाच्यः लक्ष्यः व्यञ्जकश्च। परञ्च क्वचित् एतेभ्यः त्रिभ्यः अतिरिक्तोऽपि अर्थः ज्ञायते स च तात्पर्यार्थः। अयं हि तात्पर्यार्थः वाक्यार्थ एव उच्यते। अतएव तत्र लिखितं तात्पर्यार्थेषु केषुचिदिति। इत्थञ्च शब्दस्य प्रामुख्येन भेदत्रयम् एवं त्रयाणामपि शब्दानां क्रमशस्ते अर्थाः वाच्यार्थः लक्ष्यार्थः व्यङ्ग्यार्थश्च। परञ्च एतेभ्यः त्रिभ्यः शब्देभ्यः ये त्रयोः अर्थाः भवन्ति तत्र शक्तिरपि त्रिधा वर्तते। साहित्यिकैः अविधा लक्षणा व्यञ्जना इति शब्दस्य तिस्रः शक्तयः उच्यन्ते। तत्रैव साहित्यदर्पणेऽप्युक्तम् अविधया वाच्योर्थः लक्षणया लक्ष्योर्थः व्यञ्जनया च व्यङ्ग्यार्थस्य प्रतीतिर्जायते। अतः शब्दस्य एताः तिस्रः शक्तयः वर्तन्ते। अत्र अविधा या शक्तिरुच्यते व्याकरणनिकाये। तत्रैव वृत्तिपदेन उल्लेखः क्रियते। तत्र शक्तिपदेन उल्लेखः क्रियते। तत्र वृत्तिस्तथा शक्तिः लक्षणा व्यञ्जना चैति। इत्थञ्च साहित्यनिकाये या अविधा व्याकरणनिकाये सैव शक्ति इति पदेन व्यवह्रियते। तत्र साहित्येऽप्युक्तं साक्षात् संकेतितम् अर्थं यः अविधत्ते स वाचकः शब्दः उच्यते। अयया च शक्त्या साक्षात् सांकेतितः अर्थः प्रतीयते सा शक्तिः अविधा शक्ति उच्यते। ऐसा ही अविधा शक्ति अग्रिमा अस्ति मुख्या अस्ति। लोके अस्यैव अर्थस्य प्रामुख्येन बोधः भवति। यथा गोः शब्दोच्चारणेन गोशब्दश्रवणेन प्रसिद्धस्य अर्थस्य शास्त्रादिमतः पदार्थस्य लोके बोधः जायते। अयं हि अर्थः मुख्यः अर्थः सर्वजनवेद्यः अर्थः। अतः अयं मुख्यः वर्तते। अस्य मुख्यस्य अर्थस्य बोधः यया शक्त्या सा शक्तिः अविधा शक्ति इति उच्यते। परञ्च शक्ति विषये नैयायिकानां मतम् अस्माभिः ज्ञातव्यं। तत्र नैयायिकाः वदन्ति अस्मात् शब्दादयमर्थो बोधव्यः इत्याकारा ईश्वरेच्छाशक्तिः अथवा इदं पदम् अमुम् अर्थं बोधयतु इत्याकारा वा ईश्वरेच्छाशक्तिरिति। अत्र यद् प्रकारद्वयं नैयायिकैरुच्यते तत्र कारणं भवति। एकस्मिन् प्रकारे हि पदस्य विशेष्यत्वं भवति एवं च अर्थस्य विशेषणत्वं भवति। अन्यत्र च क्वचित् पदस्यैव विशेष्यत्वं भवति अर्थस्य विशेषणत्वं भवति। इत्थञ्च पदप्रकारक अर्थ विशेष्यका या ईश्वरेच्छा
सैव शक्तिः इति तेषाम् अभिप्रायः, अथवा अर्थप्रकारक पदविशेषिकाया ईश्वरेच्छा सैव शक्तिः इति तेषाम् अभिप्रायः। अस्मात् शब्दादयमर्थो बोधव्यः, अत्र हि अर्थः बोधव्यः अस्ति। अर्थपदे अर्थपदं हि प्रथमान्तं वर्तते, अतः नैयायिकानां मते प्रथमार्थस्य तत्र साधुबोधे प्रामुख्यं भवति। अस्माभिः कमपि वैयाकरणानामपि तत्र यः प्रथमार्थः भवति, यत्र अविहितो भवति स मुख्यो भवति। अतएव अस्मात् शब्दाद् अयमर्थो बोधव्यः, अत्र अर्थः बोधव्यः। अर्थपदे प्रथमा विभक्तिः वर्तते, अर्थ अत्र उक्तः वर्तते, अतः अर्थस्य विशेष्यत्वं शब्दस्य च विशेषणत्वं। तेन अत्र शब्दप्रकारक अर्थविशेषिका ईश्वरेच्छा शक्ति इति नैयायिकानाम् अभिप्रायः। एवं च इदं पदम् अमुम् अर्थं बोधयत्। अत्र हि इदम् इति प्रथमान्तं पदं वर्तते, अतः प्रथमान्तस्य पदस्य उक्तत्वात् तस्य प्राधान्यत्वात् अत्र इदम् इत्यस्य विशेष्यत्वं वर्तते, पदस्य विशेष्यत्वं वर्तते। एवं च अमुम् अर्थं बोधयतु, अर्थ अत्र द्वितीयान्तत्वात् तत्र अनुक्तत्वं वर्तते। अतः अत्र पदविशेष्यक अर्थप्रकारक अथवा अर्थप्रकारक पद विशेषिका या ईश्वरेच्छा सा एव शक्तिः उच्यते। अस्माभिरपि दृश्यते, यद्यपि शब्देन लोके ही अर्थः बुध्यते, परञ्च शास्त्रे कदाचित् शब्देन शब्दोपि बुध्यते इति। यथा गामान इति वाक्यम् उच्चार्यते, तदा श्रोत्रा शास्त्रादिमतः पदार्थः एव आनीयते। परञ्च यदा गामुच्चार इति वाक्यं प्रयुज्यते, तदा श्रोत्रा गो इति आनुपूर्वकस्य शब्दस्यैव उच्चारणं क्रियते। अतः कदाचित् शब्दस्य विशेष्यत्वम् अर्थस्य विशेषणत्वम् अपि भवितुम् अर्हति। अतएव वाक्यपदीये भर्तृहरिणा अप्युक्तं द्वावुपादान शब्देषु शब्दौ शब्दविदो विदु एको निमित्तं शब्दानाम् अपरो अर्थे प्रयुज्यते। अर्थात लोके शब्दस्य द्विधा व्यवहारः दृश्यते। एको शब्दानां निमित्तं, शब्दानाम् इत्यस्य तत्र अर्थः स्फोटाख्यानाम् एकं तत्र निमित्तत्वेन, एकः शब्दः निमित्तत्वेन अपरो अर्थे प्रयुज्यते, अपरश्च अर्थे अर्थात् शास्त्रादिमते व्यवहारे प्रयुज्यते इति। अत्र विचारः क्रियते यन्नैयायिकैः इच्छायाः शक्तित्वम् अङ्गीकृतं। तत्र जिज्ञासा भवति यत् ईश्वरेच्छायाः शक्तित्वं कथं तैरङ्गीकृतमिति। तत्र समाधानं दीयते, यदि ईश्वरेच्छायाः शक्तित्वं नाङ्गीक्रियेत, अपितु जनानाम् इच्छाया एव शक्तित्वम् अङ्गीक्रियेत, तदा जनानाम् असंख्यत्वात् अनेकत्वात् गौरवं स्यात्। ईश्वरस्य च एकत्वात् ईश्वरेच्छायाः एव शक्तित्वम् अङ्गीकार्यमिति। यद्यपि ये आधुनिकाः नैयायिकाः सन्ति, ते इच्छा मात्रम् एव शक्तित्वेन अङ्गीकुर्वन्ति। तेषाम् अभिप्रायः अस्ति यत् देवदत्तः मदीयः पुत्रः अस्ति, तत्र तु मदीयैव इच्छा कार्यं करोति यत् मम पुत्रस्य देवदत्त इति नाम। मम पुत्रस्य देवदत्त इति यन्नामकरणं तत्तु मयैव कृतं, न ईश्वरेण कृतम्।
अतएव तत्र न ईश्वरस्य इच्छा अपितु मदीया एव इच्छा अस्ति। अतः लोक आधुनिक संकेतादि स्थले तत्र लोकस्यापि इच्छा दृश्यते व्यवहारे। अतः ईश्वरेच्छा शक्ति इत्यस्य अपेक्षया इच्छा मात्रमेव शक्तित्वेन अंगीकार्यमिति आधुनिकाः नैयायिकाः ब्रुवन्ति। इदानीम् अस्माभिः विचारः क्रियते यत् नैयायिकैः इच्छाया शक्तित्वम् अंगीकृतं तत् समीचीनं नास्ति इति। यतोहि इच्छायाः शक्तित्वं तदा एव भवितुम् अर्हति तथा तदा एव स्वीकर्तुं शक्यते यदा इच्छायाः सम्बन्धत्वं स्यात्। नहि सम्बन्धमन्तरेण कस्यापि शक्तित्वं स्वीकर्तुं शक्यते इति। परञ्च न दृश्यते इच्छायाः सम्बन्धत्वं लोके अस्माभिर्न दृश्यते इति। कथमिति? तत्र पदम् एवं च अर्थः सम्बन्धश्च यत् एतत् तृतीयं वर्तते एतेन तृतीयेन सह इच्छायाः सम्बन्धः न भवति। नहि कदाचित् कश्चित् शब्दः इच्छावान् भवति, नहि कदाचित् कश्चित् अर्थः इच्छावान् भवति, नहि कदाचित् कश्चन सम्बन्धः इच्छावान् दृश्यते। अतः इच्छायाः पदेन अर्थेन सम्बन्धेन च सम्बन्धाभावात् सम्बन्धत्वं नाङ्गीकर्तुं शक्यते। अतः सम्बन्धत्वाभावात् इच्छाया शक्तित्वम् अपि स्वीकर्तुं न शक्यते इति। यतोहि सम्बन्धः दुष्टो भवति। तदेव लिखितं सम्बन्धो हि सम्बन्धिद्वय भिन्नत्वे सति उभयाश्रितः विशिष्टबुद्धिनियामकश्च। यो हि सम्बन्धः भवति स सम्बन्धिद्वय भिन्नत्वे सति उभयाश्रितः विशिष्टबुद्धिनियामको भवति। यथा हि घटवद्भूतलम् इत्यादि स्थले यो हि प्रतियोगिको घटः यो हि अनुयोगिकं यदि अनुयोगिकं भूतलं तत्र घटस्य यः संयोगः तत्र संयोगस्य प्रतियोगिनी घटे संबंधः एवं च अनुयोगिनी भूतले संबंधः अस्ति। अतः घटवद्भूतलम् इत्यादि स्थले यथा च संयोगस्य संबंधस्य घटभूतलाभ्यां प्रतियोगी अनुयोगीभ्यां भिन्नत्वे सति प्रतियोगी अनुयोगी उभयाश्रितत्वम् एवं च तत्र घटः संयोगः तस्य आश्रयः भूतलम् इति एतादृशं यद् विशिष्ट बुद्धिः वर्तते तादृशं विशिष्ट इच्छायाः विशिष्ट बुद्धिर्न भवति। इच्छायाः पदेन अर्थेन संबंधेन च संबंधो न भवति। अतः इच्छायाः शक्तित्वम् अस्माभिः नाङ्गीकार्यमिति। ये प्राक्तनाः वैयाकरणाः सन्ति ते तु अर्थबोधजनकतां योग्यताम् एव शक्तित्वेन अङ्गीकुर्वन्ति। तेषाम् अयम् अभिप्रायः अस्ति यत् शब्देषु अर्थबोधिका अर्थजनका काचित् योग्यता आदिकालतः अनादिकालतः विद्यमाना भवति सैव योग्यता शक्तिरुच्यते इति। यथा हि चक्षुरादीन्द्रियेषु रूपादिदर्शनस्य योग्यता अनादियोग्यता विद्यमाना भवति तथैव पदेषु अर्थबोधिका अर्थजनकता रूपा योग्यता अनादिकालतः विद्यमाना वर्तते सैव योग्यता शक्ति उच्यते इति। अतएव वैयाकरणभूषणसारे तत्र शक्ति निरूपण प्रसंगे ऐसा कारिका उपस्थापिता। तत्रैव लिखितं यत् इंद्रियादीनां स्वविषयेषु अनादिर्योग्यता यथा
अनादिरर्थ शब्दानां संबंधो योग्यता तथा, अर्थात चक्षुरादीन्द्रियाणाम् इंद्रियाणां रूपादि ग्रहणेषु यथा अनादिकालतः योग्यता विद्यमाना भवति तथैव पदेऽपि पदार्थस्य बोधजनिका योग्यता अनादिकालतः विद्यमाना भवति। ऐसा एव योग्यता शक्तिः पदेन व्यवह्रियते इति। तत्रैव भर्तृहरिणा स्वकीये वाक्यपदीये अप्युक्तं यथा तत्र तेजसि ग्राह्यत्वं ग्राह्यकत्वञ्च द्वे शक्ति वर्तेते तथैव शब्दे अपि ग्राह्यत्वं ग्राहकत्वञ्च द्वे शक्ति वर्तेते। अतः शब्दः कदाचित् अन्यं पदार्थं गृह्णाति ग्राहयति बोधयति, कदाचित् स्वमपि बोधयति। यथा गाम आनय इत्यादौ शासनादि मदर्थस्य पदार्थस्य बोधं कारयति, एवं गामुच्चारय इत्यादि तो गकारोकार विसर्जनीयानां वर्ण समूहानामेव बोधं कारयति। अतः यथा तेजसि तेज पदार्थे वर्णौ सूर्ये वा अनादिकालतः ग्राह्य रूपा ग्राहकता रूपा योग्यता विद्यमाना भवति तथैव शब्देपि अर्थबोधजनिका योग्यता विद्यमाना भवति। ऐसा एव अर्थबोधजनकता शक्तिरित्युच्यते इति। परञ्च नागेशस्य अत्रापि विमतिः वर्तते। नागेशेनोक्तं यत् एषा हि योग्यता शब्दे तिष्ठति न त्वर्थे तिष्ठति। यदि शब्दे एव तिष्ठति तदा अत्रापि बोधजनकताया योग्यता वर्तते, तस्याः योग्यतायाः सम्बन्धत्वम् अस्माभिः नाङ्गीकर्तुं शक्यते यतो हि सम्बन्धस्य दुष्टत्वात्। अतः नागेशभट्टमतेन उच्यते यत् प्राचीनैर्वैयाकरणैरपि बोधजनकता रूपा योग्यता शक्तित्वेन अङ्गीकृता सापि समीचीना नास्ति। अतः वाच्यवाचक भावा परपर्याया एव तत्र शक्तित्वेन अस्माभिः अङ्गीकार्यमिति। वाच्यवाचक भावा पर्याया अर्थात वाचक भावः यः सम्बन्धः सैव शक्तिरिति पदेन व्यवह्रियते इति। इत्थञ्च कस्यचित् शब्दस्य श्रवणेन तत्र शब्दे विद्यमाना या अर्थ शक्यतायाः अपि शक्यस्यापि बोधः जायते, शब्दस्यापि बोधः जायते। एवं च तत्र पदपदार्थयोः यः सम्बन्धः तस्य सम्बन्धस्यापि बोधः जायते। अतएव को शब्दश्रवणेन शासनादिमतः पदार्थस्य स्मरणं जायते, शासनादिमद पदार्थस्य दर्शनेन गो शब्दस्य स्मरणं जायते। अतएव भाष्यकारेण उक्तं यत् शब्दार्थयोः यः सम्बन्धः वर्तते स सम्बन्धः प्रत्यभिज्ञाबलात् अभेदत्वेन प्रतीतिर्जायते। अतः योऽयं शब्दः सोऽर्थः योऽर्थः स शब्दः इति। अतएव अर्थदर्शनेन शब्दस्य स्मरणं शब्दोच्चारणेन च अर्थस्य स्मरणं जायते इति। अत्र यः वर्तते तत् इतरेतराध्यासमूलकं तादात्म्यं वर्तते। स सम्बन्धः इतरेतराध्यासमूलकं तादात्म्यः अर्थात तादात्म्यरूपः यः सम्बन्धः अस्ति सैव शक्तिः अस्माभिः स्वीक्रियते। तत्र श्रीमता नागेशभट्टेन तादात्म्यस्यापि लक्षणं तत्र अविहितं। तादात्म्यं हि तद्भिन्नत्वे सति तद् अभेदेन प्रतीयमानत्वमिति। अत्र तद्भिन्नत्वे सति तद् अभेदेन प्रतीयमानत्वम् इत्थञ्च भेदाभेदसमनियतत्वं तादात्म्यं वर्तते। अतः
यः अर्थः अस्माभिः दृश्यते स शब्दात् भिन्नः अस्ति, परञ्च अभेदेन प्रतीतिर्जायते। अतः अस्माभिर्वैयाकरणैः ओम इत्येकाक्षरं ब्रह्म इति यः ओम इत्येकाक्षरं वर्तते तस्मिन् ब्रह्मणः अभेदेन प्रतीतिः रामेति द्वयक्षरं नाम मानभङ्गः पिनाकिना इत्यत्र राम इति द्वयक्षरं यद् वर्तते तत्र राम अर्थात तत्र मर्यादा पुरुषोत्तमस्य अभेदेन प्रतीतिर्जायते। अतएव ये ऋषयः महात्मानः भवन् ते राम राम इति जपन्तः दृश्यन्ते इति। अतः अस्माभिर्वैयाकरणैः शब्दार्थयोः अभेदेन तादात्म्येन सम्बन्धः स्वीक्रियते। अयमेव सम्बन्धः अस्माकं कृते शक्तिरिति। परञ्च अत्र नैयायिकाः आक्षेपन्ति यदि शब्दार्थयोस्तादात्म्यम् अभेदो वा अस्माभिरङ्गीक्रियते वैयाकरणैः तदा नैयायिकानाम् आक्षेपः वर्तते यत् कृपाणशब्दोच्चारणेन जिह्वाया क्षेदस्य आपत्तिः एवं च गुडशब्दोच्चारणेन तत्र मुखे माधुर्यस्य प्रतीतिः कुतो न भवतीति। परञ्च तैरिदं ज्ञातव्यम् अस्माभिः उक्तं भेदाभेदसमन्वयतत्त्वमिति। तत्र भेदः प्राधान्येन अस्ति, भेदः वास्तविकः अस्ति, अभेदः काल्पनिकः अस्ति। अतः भेदत्वात् तत्र गुडशब्दोच्चारणे मुखे माधुर्यस्य प्रतीतिर्न भवतीति। एवं च तत्र भेदत्वादेव कृपाणशब्दोच्चारणेन जिह्वाया छेदस्य आपत्तिर्न भवति। अतएव भेदाभेद समन्वयतत्त्वमुक्तम्। किंच अस्माभिः वैयाकरणैः बौद्धार्थः अङ्गीक्रियते। यः बौद्धार्थो भवति स बाह्यार्थशून्यो भवति। तेन बाह्यार्थशून्येन अर्थेन यदि कृपाणशब्दस्य उच्चारणं क्रियतेपि तदा बुद्धौ यः अर्थः अस्माभिर्ज्ञायते तत्र बाह्यार्थशून्यत्वेन बाह्यार्थस्य यः प्रतीतिः तस्य बुद्धेः भवितुं नार्हति। यदि वै बौद्धार्थः अस्माभिर्नाङ्गीक्रियेत तदा एष बन्ध्या सुतो याति खपुष्पकृतशेखरः कूर्मक्षीरचये स्नातः शशशृङ्गधनुर्धरः। अत्र बन्ध्यासुतस्य लोके सुतराम् अभावात् या काचित् स्त्री बन्ध्या तस्या सुतः भवितुं नार्हति। सुतः यदि तस्या भवति चेत् सा बन्ध्या भवितुं नार्हति। अतः लोके भूमौ तत्र कुसुमस्य उत्पत्तिर्दृश्यते, गगने कुसुमस्य उत्पत्तिर्न दृश्यते। परञ्च बौद्धार्थस्वीकारेण तदपि भवितुम् अर्हति। लोके तत्र शशकस्य शृङ्गः न भवति, परञ्च बुद्धौ कल्पना तु कर्तुं शक्यते एव। लोके तत्र कूर्मस्य क्षीरं न भवति, परञ्च बुद्धौ कल्पना कर्तुं शक्यते। अतः बौद्धार्थस्वीकारेणैव एतादृशेषु स्थलेषु लौकिकार्थशून्येऽपि पदेषु अर्थवत्वं स्वीकृत्य अर्थवत्वात् प्रातिपदिकसंज्ञा प्रातिपदिकत्व च तत्र पदत्वस्य प्रतीतिर्जायते। इत्थञ्च नैयायिकैः यत् इच्छा या शक्तित्वेन स्वीकारः कृतः स अस्माभिर्वैयाकरणैः स्वीकर्तुं न शक्यते इच्छायाः सम्बन्धत्वाभावात्। अतः नैयायिक तत् नागेशस्य यन्मतं तदेव अस्माभिः स्वीकार्यमिति। इदानीं पुनः चर्चा क्रियते यत् शब्दः यः सार्थकः भवति तत्र शब्दस्यापि भेदः अस्ति कृतः। तत्र शक्तेर्भेदत्वेन तत्र मञ्जूषादिग्रन्थेषु
अस्य उल्लेखः अस्ति रूढ़ि यौगिकः योगरूढ़िश्च। अर्थात ऐसा शक्ति त्रिधा अस्ति, रूढ़ि रूपा, यौगिकी रूपा, योग शक्ति रूपा च इति। एतेन शब्दोऽपि त्रिविधः जायते, यो अयं वाचिकः शब्दः सोऽपि त्रिविधः जायते। तत्र यः रूढ़ः शब्दः एकः, यौगिकः शब्दः द्वितीयः, एवं च योगरूढ़ शब्दश्च तृतीयः। इदानीं विचारः क्रियते यत् कथं ज्ञायेत अयं शब्दः रूढ़ः, कथं ज्ञायते अत्र रूढ़ि शक्तिः, कथं ज्ञायते अयं शब्दः यौगिकः, कथं ज्ञायते अत्र यौगिकी शक्तिः, कथं ज्ञायते अयं योगरूढ़ शब्दः, कथं ज्ञायते अत्र योगरूढ़ि शक्तिः वर्तते इति। तत्र तद्विषयेपि ग्रन्थकर्त्रा स्वस्मिन् ग्रन्थे बहु प्रतिपादितं वर्तते। तत्र अवयवार्थशून्यत्वे सति समुदायार्थबोधिकाया शक्ति सा रूढ़ि उच्यते। अर्थात यत्र अवयवार्थस्य प्रतीतिर् न जायते, समूहार्थस्यैव प्रतीतिर् जायते, सा रूढ़ि शक्ति उच्यते। एतादृशं यत् पदं तदेव पदं रूढ़म् इति उच्यते। उदाहरणार्थं मणिशब्दः वर्तते। अत्र मन धातुः वर्तते, मन अवबोधने इति। अत्र उणादि प्रत्ययः यदि इन प्रत्ययः क्रियते चेत् तदा तत्र मणिशब्दस्य सिद्धिर्जायते। परञ्च मणिशब्दस्य लोकी अर्थः रत्नं भवति। तत्र न हि मनधात्वर्थः न वा इन प्रत्यार्थः दृश्यते। अतः अवयवार्थशून्यत्वे सति समुदायार्थबोधिकाया शक्तिः सा रूढ़िः उच्यते इति। परञ्च यत्र अवयवार्थस्य बोधः जायते स भवति यौगिकः शब्दः, सा च भवति यौगिकी शब्दी। अतः अवयवार्थबोधकत्वं यथा च पाचकशब्दः वर्तते। शब्देऽस्मिन् पच डुपचष् पाके इति धातुः वर्तते। एवं च णवुल् प्रत्ययः कर्तर्थे वर्तते। तेन च पाकक्रियाकर्ता इति पाचकशब्दस्य अर्थः भवति। लोकेऽपि दृश्यते यः पाकक्रियां करोति स पाचकः उच्यते। अतः अवयवार्थस्य प्रतीतिर्जायते। अतः अतएव अत्र यौगिकी शक्तिः वर्तते, अयं हि यौगिकः शब्दः वर्तते। परञ्च यत्र अवयवार्थबोधकत्वेपि विशिष्टार्थबोधिका शक्ति सा योगरूढ़िरुच्यते। अत्र हि अवयवार्थस्य बोधकत्वेपि विशिष्टार्थस्यैव बोधः जायते। यथा पंकजपदमिति। अत्र पंकम नाम आर्द्रमृत्तिका, तस्मात् जायते यत् तत् पंकजम् उच्यते इति। यथा पद्मम्, अर्थात पद्मस्य उत्पत्तिः पंकजात् जायते। अर्थात तत्र पद में पंकज जाते, पद में अवयवार्थस्य अपि प्रतीतिर्वर्तते, परञ्च विशिष्टार्थस्य बोधः जायते। स च पद्मत्वे नैव बोधः। एतेन यदि पंकजात् शैवालादिकम् अपि उत्पद्यते तदा योगरूढिबलेन केवलस्य पद्मस्य बोधः जायते। अवयवार्थस्य पंकातिरिक्तस्य अन्यस्य पदार्थस्य शैवालादिकस्य बोधः न जायते। अतः समुदायार्थबोधकत्वेपि विशिष्टार्थबोधकत्वं योगरूढिरिति। परञ्च कदाचित् एकस्यैव पदस्य योगशक्त्या भिन्नः अर्थः, एवं च तत्र रूढशक्त्या भिन्नः अर्थः, तस्यैव पदस्य यौगिक्या शक्त्या भिन्नः अर्थः गृह्यते।
एतादृशेषु स्थलेषु यौगिकरूढिरिति अतिरिक्ता एका शक्तिरपि अंगीक्रियते। एतच्च आर्हात् इति सूत्रस्य भाष्ये भगवता पतंजलिना उक्तं। तस्य उद्धरणं नागेश भट्टेनापि सिद्धान्तमञ्जूषायां, लघुमञ्जूषायां, परमलघुमञ्जूषायां च कृतं। तस्य हि उदाहरणम् अश्वगन्धा इति। अश्वगन्धा इत्यत्र अश्वगन्धवद्युक्ता या शाला सा यौगिकबलेन अश्वशाला शब्दः यौगिकबलेन बाजिशालायां प्रयुज्यते। परञ्च औषधिविशेषे अश्वगन्धा शब्दः रूढः वर्तते। इत्थञ्च अश्वगन्धा इत्येकस्य पदस्य रूढ्या शक्त्या तत्र औषधिविशेषः अर्थः, यौगिक्या च शक्त्या तत्र बाजिशाला विशेषः अर्थः। एवमेव मण्डप इति पदं वर्तते। तत्र मण्डप इत्यस्यापि अर्थद्वयं। यदि रूढशब्देन क्रियते तदा मण्डपः गृहविशेषः, यथा विवाहमण्डपं, सभामण्डपम् इति। परञ्च मण्डं पिबति इति मण्डपः यद्येवं यौगिकः अर्थः स्वीक्रियते तदा मण्ड पानकर्ता इति अपरः अर्थः बुध्यते। अतः अस्माभिर्वैयाकरणैः तत्र शक्तेः भेदचतुष्टयम् अङ्गीक्रियते। रूढि, यौगिकी, योगरूढि एवं च यौगिकरूढिरिति। इदानीं पुनः विचारः क्रियते यत् शब्दः वर्तते तत्र अर्थबोधिका या शक्तिः वर्तते सा साधु शब्दे वर्तते अथवा असाधु शब्दे अपशब्देपि वर्तते इति। अत्रापि बहु विवादः वर्तते। ये वैयाकरणाः सन्ति ते वदन्ति यथा साधु शब्दे अर्थजनिका शक्ति, अर्थबोधिका शक्ति, तथैव अपशब्देपि अर्थबोधजनिका शक्तिः वर्तते। परञ्च ये नैयायिकाः सन्ति ते वदन्ति साधु शब्दे एव अर्थबोधिका शक्तिः वर्तते, न असाधु शब्दे नापशब्दे इति। तेषाम् अभिप्रायः अस्ति साधु शब्दश्रवणेन तत्र असाधु शब्दश्रवणेन साधु शब्दस्य स्मरणं जायते, अतः असाधु शब्देपि साधु शब्दार्थस्य बोधः जायते इति नैयायिकानाम् अभिप्रायः अस्ति। यथा च गौः इति साधु शब्दः अस्ति, तदा गौः इत्यस्य स्थाने कश्चित् गो इति उच्चारयति। गौः गच्छति इति वाक्यस्य स्थाने गो गच्छति इति कश्चित् उच्चारयति, अथवा तत्र गोणी गच्छति इति उच्चारयति। तदा गोणी इति अपशब्दं श्रुत्वा तत्र गौः इति साधुशब्दस्य स्मरणं जायते। एवं च तत्रापि शास्त्रादिमतः पदार्थस्य बोधः जायते इति नैयायिकानाम् अभिप्रायः अस्ति। यत्थञ्च घटपदेन कम्बुग्रीवादिमदर्थस्य बोधः भवति। परञ्च यदि घटशब्दः नोच्चार्यते तत्र गगरीशब्दः अपभ्रंशः शब्दः लौकिकशब्दः उच्चार्यते, तदा गगरीशब्दश्रवणेन घटशब्दस्य स्मरणं जायते। एवं च साधुशब्दस्मरणेन तत्र अर्थबोधः जायते इति नैयायिकानाम् अभिप्रायः। परञ्च वयं वैयाकरणाः यथा साधुशब्दे शक्तिं स्वीकुर्मः तथा अशब्देपि अपशब्देपि शक्तिं स्वीकुर्मः। अतएव श्रीमता भाष्यकारेण महाभाष्ये उक्तं समानायामेव अर्थावगतिः शब्दैश्चापशब्दैश्च। अर्थस्य ज्ञानं तु यथा शब्दैः भवति तथा अपशब्दैरपि भवति। अतः यदि तत्र
विदुषः मुखात् साधु शब्दः श्रूयते तत्रापि तत्र अर्थबोधः जायते। गोविन्दः आगच्छति, अत्र गोविन्द शब्दं श्रुत्वा अयं हि साधु शब्दः परञ्च गोरक्षकः अथवा श्रीकृष्णः। परञ्च गोविन्द इत्यस्य स्थाने यदि कश्चित् ग्राम्यो जनः गोविन्द इति शब्दम् उच्चारयति तथापि तत्र अर्थबोधः जायते इति। यदि अपशब्देनापि अर्थबोधः जायते तदा साधुशब्दज्ञाने एतादृशः श्रमः अस्माभिः कथं क्रियेत तत्र उच्यते साधुशब्दज्ञानेन पुण्यं भवति। अतएव पुण्यजनकतावच्छेदकत्वं साधुत्वम् उच्यते इति। अतः साधुशब्दैरेव अर्थः ज्ञातव्यः नापशब्दैः इति स्वयं भाष्यकारः वदति। अर्थात पुण्याय साधुशब्दः प्रयोक्तव्यः। अतएव वाक्यपदीयेष्वपि ग्रन्थेषु भर्तृहरिणा अप्युक्तं साधुशब्दस्य प्रयोगः तत्र पुण्याय कर्तव्य इष्टबुद्ध्यर्थञ्च इष्टलाभाय च एवं च तत्र अभिवृद्धये तत्र साधुशब्दस्य प्रयोगः कर्तव्य इति। अतः पुण्यपापदृष्ट्या तयोः पार्थक्यं वर्तते, अर्थबोधने तत्र पार्थक्यं नास्ति। अतः साधुशब्दः एव अस्माभिः प्रयोक्तव्यः, न असाधुशब्दः अपशब्दो वा इति। पुनः विचारः क्रियते शक्तिप्रकरणे एव कदाचित् अनेकार्थकाः शब्दाः भवन्ति। कथञ्चित् ज्ञायते यत् अस्य शब्दस्य अयमेव अत्र अर्थः इति। तत्रापि ग्रन्थकारैः अनेकानि कारणानि उपस्थापितानि वर्तन्ते। तत्र हि भर्तृहरिणा उक्ता कारिका वर्तते संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिङ्गञ्च शब्दस्यान्यस्य सन्निधि सामर्थ्यमौचिती देशः कालः व्यक्तिश्वरादयः शब्दार्थस्यानवच्छेदे हि विशेषस्मृति हेतवः। अर्थात ये शब्द श्रवणे अनेकार्थकाः ये शब्दाः भवन्ति तत्र यदा सन्देहः जायते तदा एभिः उपायैः सन्देहस्य निराकरणम् अस्माभिः कर्तव्यमिति। संयोगो विप्रयोगश्च अस्याः कारिकायाः विस्तृतं व्याख्यानं न उपस्थापयिष्यामि, यतोहि अनन्तरं लक्षणा अपि अस्ति, व्यञ्जनविषयेपि वक्तव्यम् अस्ति। तथापि संक्षेपतया इदानीम् उच्यते। यथा च उच्चारणं क्रियते सवत्सा धेनुः। अत्र धेनुपदस्य अर्थः अस्माभिः सकृत् प्रसूता धेनुः। सकृत् प्रसूता गविर्वा भवेत्, सकृत् प्रसूता स्त्री वा भवेत् धेनु उच्यते। तदा तत्र वत्सपद साहचर्येण गवि एव नियम्यते, न स्त्री इति। यतोहि वत्स शब्दस्य प्रयोगः गो सन्ततौ एव। अतः वत्सपद संयोगेन तत्र सवत्सा धेनुः धेनुपदेन यद्यपि सकृत् प्रसूता स्त्री अपि गवि अपि ग्रहीतुं शक्यते, परञ्च वत्सपद सहयोगेन तत्र धेनुरेव गृह्यते, गवि एव गृह्यते, अर्थात गव्यर्थे एव नियम्यते। कश्चित् वदति लोके तु धेनु शब्देन गवि एव उच्यते। तदा तत्र अन्यत् उदाहरणमपि ग्रन्थकारैः काव्यप्रकाशादिषु स्वीकृतं। तत्र सशङ्खचक्रो हरिरिति। हरिशब्दस्तत्र अनेकार्थको वर्तते। हरिशब्दस्य अहि अर्थः मर्कटोप्यर्थः विष्णुरप्यर्थः अस्ति, परञ्च शङ्खचक्रयुक्तस्तु भगवान् विष्णुरेव।
अतः शंखचक्रपद सान्निध्येन संयोगेन हरिपदस्य अनेकार्थस्य तत्र विष्णौ एव नियमनं भवति। एवमेव असंख्यचक्रो हरि अवत्सादेनु इत्यत्र तत्र शंखपद संयोगाभावात् विष्णुरेव गृह्यते। इत्थञ्च संयोगो विप्रयोगश्च साहचर्यं विरोधिता। अत्र साहचर्यस्य सादृश्यमेव अर्थः भाष्यकारेण स्वीकृतम्। सहचरतीति सहचर एवं च सहचरस्य भाव्यं साहचर्यं। कश्चित् सहचरणशीलः अर्थः, परञ्च भाष्यकारः अत्र साहचर्यस्य सादृश्यम् एव अर्थः गृहीतः अस्ति। तत्र यथा रामलक्ष्मणौ इत्यपि ग्रहीतुं शक्यते। तत्र रामपदस्य बलरामः, परशुरामः, मर्यादपुरुषोत्तम श्रीरामः इति अनेकार्थाः वर्तन्ते। परञ्च तत्र लक्ष्मणपदसाहचर्येण तत्र रामपदस्य दाशरथिपुत्रः दाशरथिः रामः एव गृहीतो भवति। एवं विरोधेनापि तत्र साहचर्यं विरोधिता। विरोचेधेन राम अर्जुन गतिस्तयोः। अत्र रामपदेन परशुरामस्य, अर्जुनपदेन कार्तवीर्यस्य ग्रहणं क्रियते, यतो हि तयोर्विरोधः दृष्टा अस्ति। अतः एतावन्ति कारणानि भवन्ति। यैः कारणैः अनेकार्थकानां शब्दानाम् एकस्मिन् अर्थे नियमनं भवति। अग्रे उदाहरणानि ग्रन्थे बहुत्र अस्माभिः दृश्यन्ते एव। एवं च अर्थः प्रकरणं लिङ्गञ्च शब्दस्यान्यस्य सन्निधि सामर्थ्यमौचिती देशः कालः व्यक्तिस्वरादयः इति तत्र अस्ति काव्यप्रकाशे। एवं च वैयाकरण सिद्धांत मंजूषायां, सिद्धांत मंजूषायां, साहित्य दर्पणे सर्वत्र एषा कारिका उद्धृता वर्तते। अतः तत्र अस्माभिः द्रष्टुं शक्यते इति। इदानीं वृत्तेर्यः द्वितीयः भेदः अस्ति, तद्विषये चर्चा क्रियते। लक्षणा इति। यथा च मया प्रस्तावकाले एव उक्तं यत् तत्र अभिधा लक्षणा व्यञ्जना इति। अशब्दोऽपि त्रिविधः उक्तः। तत्र वाचिका, लक्षिका, व्यञ्जकश्च। तदा लक्षणा वृत्ति का लक्षणायाः किं लक्षणम् अत्रापि प्राथम्येन नैयायिकाः उपस्थाप्यन्ते। नैयायिकाः वदन्ति स्वशक्यसम्बन्धो लक्षणा इति। अत्र स्वं पदेन तत्र लाक्षणिकं यत् पदं तद्ग्राह्यम्। अशक्यपदेन तत्र शक्त्या अविधया बोध्यो यो अर्थः सग्राह्य। अतस्य यः सम्बन्धः सा एव लक्षणा भवति। यथा गङ्गायां घोषः इति वाक्यम् अस्ति। अत्र गंगापदेन शक्त्या अविधया भागीरथ रथ खाता वच्छिन्न जल प्रवाह अर्थः बुध्यते। अघोषपदेन आभीरपल्ली घोषः इति। अत्र यत् पदद्वयं वर्तते तयोः द्वयोरपि पदयोः पदार्थयोर्वा अन्वयो भवति न वा भवति इति विचारः क्रियता। यदि अन्वयः भवति चेत् तदा वाक्यार्थः भवितुमर्हति। यदि अन्वयः भवितुं नार्हति तदा वाक्यार्थः भवितुं नार्हति। तदा यः शक्त्या बोध्या अर्थः गङ्गापदवाच्यः भगीरथ रथ खाता वच्चिन्न जल प्रवाह यः च आभीर पल्ली घोषा घोष पदवाच्यः एतयोर् द्वयोः अर्थयोः परस्परम् अन्वयस्य उपपत्तिर्न जायते। उपपत्तिर्नाम संगतिर्न जायते।
यदा अन्वयस्य उपपत्तिर न जायते अनुपपत्तिर भवति तदा एव लक्षणा कर्तव्या भवति। अतएव लक्षणायाः कारणमपि अन्वयानुपपत्तिर लक्षणायाः बीजम् इति ग्रंथकारे उक्तम्। द्वयोः पदार्थयोः यदि परस्परम् अन्वयस्य अनुपत्तिर्जायेत तदा तत्र लक्षणा करणीया भवति, यतो हि परस्परम् अर्थबोधाय अन्वयः आवश्यकः। अत्र स्वं पदेन गंगापदं ग्राह्यम्। गंगापदस्य यो हि लक्ष्यार्थः स तटः, तस्य लक्ष्यार्थस्य सत्यार्थेन बोधः यः जलं तेन सह यः सम्बन्धः सामीप्यादि सम्बन्धः सैव लक्षणा उच्यते इति। तदा घोषस्य आधारता जले भवितुं नार्हति, परञ्च तटे तु भवितुम् अर्हति। अतः गंगापदस्य यः मुख्य अर्थः तम अर्थं प्रबाध्य तत्सम्बद्धः यदि अन्यः अर्थः रूढ्या प्रयोजनेन वा गृह्यते सैव लक्षणा इत्युच्यते। अतएव आचार्य मम्मटेनापि उक्तं काव्यप्रकाशे मुख्यार्थबाधे तद्योगे रूढितोऽथ प्रयोजनात् अन्योर्थो लक्ष्यते यत्सा लक्षणारोपिता क्रिया। लक्षणा व्यापारः वर्तते। मम्मटेन शक्तिविषये अपि व्यापारे अस्यैव व्यापारः अविधा व्यापारः। मम्मटेन अविधायाः अपि व्यापारत्वेन बोधः, अत्रापि लक्षणायाः अपि व्यापारत्वेन बोधः। अतः मुख्यार्थः मुख्यार्थबाधे मुख्यार्थस्य बाधे जाते मुख्यार्थेन यदि इतर पदार्थस्य अन्वयः न जायते तदा मुख्यार्थस्य बाधं कृत्वा तद्योगे अर्थात् तेन मुख्यार्थेन सम्बद्धः यः अन्यः अर्थः स लक्षणया बोध्यते। तेन अर्थेन पदार्थान्तरस्य अन्वयः भवति। अतः वाक्यर्थस्य अवगमनं जायते इति। यत्थञ्च लक्षणा यां रूढिर्वा भवेत् प्रयोजनं वा भवेत् तद् आवश्यकमिति। रूढ्या अपि यथा कर्मणि कुशलः। अत्र कर्मणि कुशलः इत्यत्र व्युत्पत्तिलभ्यः अर्थः यः कुशलः इत्यस्य कुशान् लातीति कुशलः, एतादृशः व्युत्पत्तिलभ्यः अर्थः नाङ्गीक्रियते, अपितु तत्र निपुणार्थकः कुशलः इति। कर्मकरणे अयं चतुरः अयं प्रवीणः अर्थः। अतएव यदि कुशान् लातीति कुशलः शक्त्या बोध्यः व्युत्पत्तिलभ्यः अर्थः ज्ञायेत तदा परस्परम् अन्वयः भवितुं नार्हति। अतः एतयोर्द्वयोर्पदयोः अनन्वये जाते केनार्थेन सह अन्वयः भवितुम् अर्हति येनार्थेन सह अन्वयः भवितुम् अर्हति मुख्यार्थस्य बाधं कृत्वा स एव अर्थः तेन पदेन ज्ञातव्यो भवति। एतादृशः यः अन्यः अर्थः स लक्ष्यार्थः उच्यते इति। अतएव लक्षणाविषये नैयायिकानाम् एतद्मतमासीत्। लक्षणं तु नैयायिकाः अङ्गीकुर्वन्त्येव, साहित्यकाः अप्यङ्गीकुर्वन्त्येव। वैयाकरणानां कोऽभिप्रायः इति कालान्तरे वक्ष्यते। इदानीं विचारः क्रियते एषा
लक्षणा मुख्यतया द्विधा वर्तते, गौणी शुद्धा च। तत्र स्वनिरूपित सादृश्य संबंधेन शक्यार्थ बोधिनी या सा गौणी वर्तते। अर्थात सादृश्य संबंधेन शक्यार्थ बोधिका सा गौणी इति। यथा गौर्बाहिका, यथा आयुर्घृतम्। अत्र सादृश्यं वर्तते, जाड्येन मान्द्येन गोगत जाड्यं वर्तते। ये गवि जाड्यत्व मान्द्यत्व धर्माः वर्तन्ते, तेषां धर्मणाम् अत्र आरोपः क्रियते बाहिके। अतः एषा सारूपा अपि वक्तुं शक्यते। अस्तु, तत्सादृश्य संबंधेन यत्र शक्यार्थस्य प्रतीतिर्जायते सा गौणी उच्यते। एवं सादृश्येतर संबंधेन यत्र बोधः जायते सा शुद्धा भवति। यथा गंगायां घोष, अत्र तु सादृश्येतर संयोगादि संबंधः वर्तते। अतः संयोग संबंधेन द्वितीयः यः तटार्थः बुध्यते। अतः गंगायां घोष अत्र शुद्धा वर्तते। एवं च यत्र सादृश्य संबंधेन बोधः जायते तत्र गौणी भवति इति प्रामुख्येन भेदद्वयं कृतमस्ति। परञ्च प्रकारान्तरेणापि अस्य भेदद्वयं ग्रन्थेषु वर्णितं वर्तते। जहल्लक्षणा अजहल्लक्षणा च। तत्र पदानि जहाति स्वम् इति जहात् स्वः। अजहात् स्वः अर्थः यस्यां सा जहात् स्वार्थः। अर्थात यत्र पदानि स्वकीयम् अर्थं जहति सा जहात् स्वार्थः। यथा गंगायां घोष, अत्र गंगा पदस्य यो हि अर्थः भगीरथ रथखाता वच्छिन्न जल प्रवाह, अस्य अर्थस्य गंगा पदं जहाति। एवं अन्यस्य अर्थस्य प्रतीतिर्जायते। अतः गंगायां घोष अत्र हि जहत् स्वार्थः वृत्ति वर्तते। यत्र पदानि स्वं न अजहति तत् अजहत् स्वः। अजहत् स्वः अर्थः यस्यां सा अजहत् स्वार्थः। यथा छत्रिणो यान्ति, अत्र छत्रिणः सह केचन अछत्रिणः अपि वर्तन्ते। परञ्च तत्र छत्री संयोगेन अछत्रिणामपि बोधः जायते। तो स्वार्थस्य क्षत्रियस्य छत्रधारण पुरुषस्य तत्र त्यागो न भवति। परञ्च तदितरस्यापि ग्रहणं भवति। कुन्ताः प्रविशन्ति या कुन्तान् प्रवेशाय। अत्र अचेतनभूताः ये कुन्ताः तेषां तु प्रवेशण क्रिया भवितुं नार्हति। अतः कुन्त सहित पुरुषान् प्रवेश इति बोधः। तत्र कुन्त इति पदं स्वार्थं न जहाति। अतः अत्र अजहत् स्वार्थ। काकेभ्यो दधिरक्षता, तत्र
काक सहित दध्युपघातकाः ये बिडालादयः तेषामपि बोधः जायते। अतः एतादृशेषु स्थलेषु यत् पदं तत् स्वम् अर्थं न जहाति, अतः जहत्स्वः अजहत्स्वः अर्थः अस्ति अस्याम्। अत्र अर्थं जहाति न जहाति, अतः अजहत्स्वः अजहत्स्वः अर्थः यस्यां सा अजहत्स्वः स्वार्थः इति वर्तते। इत्थं च व्याकरणग्रन्थेषु लक्षणायाः भेदस्य विषये यथा चर्चा आसीत्, तथैव साहित्यिके ग्रन्थेष्वपि लक्षणायाः भेदविषये उक्तम् अस्ति। तत्रैव तेन उक्तं सादृश्येतरसम्बन्धबोधिका शुद्धा इति, सादृश्यसम्बन्धेन शक्यार्थबोधिका तत्र गौणी इति। पुनः शुद्धा लक्षणायाः भेदद्वयं कल्पितं वर्तते, उपादानलक्षणा लक्षणलक्षणा च। तो उपादानलक्षणा इत्यस्य उपादानं नाम ग्रहणं, स्वपदस्यार्थस्यापि ग्रहणं करोति, एवं च तदितर पदार्थस्यापि ग्रहणं करोति। अतः अस्य लक्षणायाः नाम उपादानलक्षणा वर्तते। लक्षणलक्षणायाः अपि यथा गंगागत शैत्य पावनत्व धर्मः विद्यते, तेनैव लक्षणेन यदि लक्षितं स्यात् तदा लक्षणलक्षणा। यथा गंगायां स्नानेन शरीरं निर्मलं जायते, शैत्यस्य अनुभूतिर्भवति, तथैव गंगायाः तटे स्थितेपि शैत्यपावनत्वस्य प्रतीतिर्जायते। अतः तादृशं लक्षणं यथा गंगायां जले तथैव तटेपि वर्तते। अतएव लक्षणलक्षणायाः एतद् उदाहरणं गंगायां घोषा इत्यासीत्। गौडीलक्षणायाः विषयेपि मया उक्तं, गौर्बाहिकः आयुर्घृतं। परञ्च गौडीलक्षणायाः अपि साहित्ये पुनः भेदः कृतः अस्ति। एकस्य तत्रैव वर्तते, यथा सारोपा अन्या च साध्यवसाना इति। या सारोपा भवति तत्र परस्परं समानाधिकरण्यं भवति। आरोप्यमाणस्य आरोप्यविषयस्य गौर्बाहिकः इत्यत्र यथा गौः इति प्रथमान्तं पदं, तथा बाहिकः अपि प्रथमान्तं पदम्। एतयोर्द्वयोः पदयोर् यः भेदः स अपहनुतभेदः, अर्थात भेदः अपहनुतः नास्ति, पृथक्तया दृश्यते। यत्र आरोप्यमाणः आरोप्यविषयः अपहनुतभेदौ निर्देश्यते तत्र भवति सारोपा। अर्थात यत्र एवं भवति, यत्र परस्परं भेदः अपहनुतः स्यात् तदा साध्यवसाना इति गौरेवायम्। वयं पश्यामः, यदा कन्यादानस्य अवसरः भवति तदा कश्चित् कन्यापिता वरपक्षं कन्यायाः विषये बोधयन् ब्रूते गौरेवेयम्। तस्य अभिप्रायः यथा गौः भवति शान्ता, तथैव मदीया पुत्री शान्ता अस्ति, गौरेवायम्। अत्र परस्पर अंतर्भावः कृतः अस्ति। अतः साध्यवसाना उच्यते आयुरेवेदम्। घृतस्य विषये
यदा क्रियते आयुरेवेदं तदा साध्यवसाना लक्षणा उच्यते इति। पुनश्च नैयायिकैः एकः अन्योपि भेदः स्वीकृतः वर्तते। स च भेदः तत्र जहद अजहल लक्षणा इति। तत्र किञ्चित् अंशस्य विशेषण अंशस्य त्यागः अविशेष्य अंशस्य ग्रहणं क्रियते। किञ्चित् अंशस्य त्यागः अकिञ्चित् अंशस्य यत्र ग्रहणं तद् जहदाजहल लक्षणा उच्यते इति। अनया लक्षणया एव तत्त्वमसि इत्यादि महावाक्यस्य संगतिः जायते। लोकेपि दृश्यते सोऽयं देवदत्तः, अर्थात यह देवदत्तः ह्यस्तने दिवसे जयपुरे मया दृष्टः स एव देवदत्तः अद्य देहल्यां दृश्यते। अतः कालभेदात् यो हि ह्यस्तन दृष्टो देवदत्तः कालभेदात् अद्यतन दृष्टो यः देवदत्तः, तत्र यदि विशेषणांशस्य तदर्थपदस्य त्यागः क्रियते तदा द्वयोरपि देवदत्तयोः ऐक्यं भवति। एवमेव तत्त्वमसीति महावाक्ये पदत्रयं वर्तते। एकं तत्पदमिति, अपरं त्वं पदमिति, तृतीयञ्च असिपदमिति। अत्र विशेषणीभूतं यत् तत्पदं तस्य यः अर्थः सर्वज्ञत्वविशिष्टः अल्पज्ञत्वविशिष्टः, तत्त्वमसीति वाक्ये तत्पदस्य सर्वज्ञत्वविशिष्टः चेतनः, त्वं पदस्य अल्पज्ञत्वविशिष्टः चेतनः। तत्र उभयोरपि विशेषणांशस्य यदि त्यागः क्रियते, विशेष्य अंशस्य ग्रहणं क्रियते, तदा द्वयोरपि चेतनयोः ऐक्यत्वात् जीवब्रह्मणयोः ऐक्यत्वं सम्पाद्यते। देवी भागवतस्य सप्तमाध्याये अपि अस्य उल्लेखः कृतो वर्तते। तत्पदेन ब्रह्म जानीयात् त्वं पदेन जीव इति। असिना तयो अभेदा सम्बन्धः, अतः तत् जीव ब्रह्मणो ऐक्यं प्रतिपाद्यते इति। अतएव अस्याः लक्षणायाः नाम जहदाजहल लक्षणा इति उच्यते। ये साहित्यिकाः सन्ति ते भागलक्षणा भागालक्षणा वा इति अङ्गीकुर्वन्ति। अतः प्रकारान्तरेण लक्षणायाः अयमप्येकः भेदः वर्तते। इत्थञ्च कदाचित् द्विरेफ इति पदे अपि तत्र लक्षणलक्षणा इति व्यवहारः क्रियते। तत्र द्विरेफ इत्यस्य अन्वयः द्वौ रेफौ यत्र असौ द्विरेफः तद्द्विरेफपदेन भ्रमरपदस्य ग्रहणं जायते। तत्रापि लक्षणलक्षणा इत्यनेन व्यवहारः, परञ्च वैयाकरणाः वदन्ति अत्र रूढः शब्दः एव ग्राह्यः, अत्र शक्तिरेव लक्षणानाङ्गीकार्या इति। यतो हि द्विरेफपदस्य पर्यायवाचे पर्यायशब्दे भ्रमरशब्दस्य उल्लेखः विद्यते। अतः शक्त्या एव बोधः कर्तव्यः, लक्षणया बोधः कर्तुं न शक्यते इति। इदानीं वैयाकरणानां मतविषये चर्चा क्रियते। अत्र मञ्जूषादिग्रन्थेषु उच्यते यद् भगवता भाष्यकारेण सर्वे सर्वार्थवाचकाः इत्युक्तम्। अर्थात सर्वेपि शब्दाः
सर्वेषाम् अर्थानां वाचकाः भवन्ति। तो यदि सर्वेपि शब्दाः सर्वेषामप्यर्थानां वाचकाः सन्त्येव तदा तात्पर्यवशात् कदाचित् अन्यः अर्थः कदाचित् च अन्यः अर्थः ग्रहीतुं शक्यते। इत्थञ्च गङ्गापदस्यैव जलरूपः अर्थः गङ्गापदस्यैव तत्र तटरूपः अर्थः स्वीकार्यः। तदा यदि वक्तुः अभिप्रायः जलार्थे वर्तते यथा गङ्गायां स्नाति तदा गङ्गापदस्य तात्पर्यं तत्र जलं ग्राह्यम्। एवं च गङ्गायां घोषा तदा गङ्गापदस्य तत्र तटे तात्पर्यः इति। अतः लक्षणायाः यद् बीजं स्वीकृतं तत्रापि अस्ति यत् तात्पर्यानुपत्तिरेव लक्षणायाः बीजम् अङ्गीकार्यम्। यदि तात्पर्य अन्वयानुपपत्तिः लक्षणायाः बीजम् अङ्गीकरिष्यते चेत् तदा गङ्गायां घोषा इत्यत्र यथा गङ्गापथस्य तटे लक्षणा कृता अस्ति तथैव घोषपदस्यापि मीने यदि लक्षणा क्रियेत तदापि अन्वयस्य उत्पत्तिः स्यात्। परञ्च वक्तुस्तथा तात्पर्यं नास्ति। अतः अन्वयानुपपत्तिः लक्षणायाः बीजम् इत्यस्य स्थाने तात्पर्यानुपत्तिरेव लक्षणायाः बीजत्वेन अङ्गीकार्यमिति। तत्र केचन वदन्ति द्वयमपि स्वीकर्तव्यं, क्वचित् अन्वयानुपपत्तिः क्वचित् च तात्पर्यानुपपत्तिः। तदा तत्र समाधानं दीयते यदि तात्पर्यानुपपत्त्या एकया एव सर्वत्र समाधानं भवितुमर्हति तदा तत्र हेतुद्वयकल्पने गौरवं वर्तते। अतः वस्तुतस्तु तात्पर्यानुपत्तिरेव लक्षणायाः बीजम् अङ्गीकार्यम्। तो मया च उक्तं यथा भाष्यकारस्य अभिप्रायः आसीत् सर्वे सर्वार्थवाचकाः तदा सर्वेषामपि पदानां सर्वेऽप्यर्थाः भवितुमर्हन्ति। अतः तात्पर्यवशात् अर्थद्वयं कर्तुं शक्यते। अतः लक्षणा इति अस्माभिर्नाङ्गीकार्या इति तेषाम् अभिप्रायः। तैरुच्यते यत् फिर पुनः नैयायिकैः आक्षेपः क्रियते यदि सर्वे सर्वार्थवाचकाः अस्माभिः स्वीक्रियेत तदा मातृपदेन पितुः बोधः स्यात्, घाटपदेन पटार्थबोधः स्यात्, पटपदेन घटार्थबोधः स्यात्। तदा तत्र उच्यते एवं न वक्तव्यं यतोहि सति तात्पर्ये अस्ति। यदि वक्तुस्तथा तात्पर्यमस्ति भवितुमर्हति, यदि वक्तुस्तथा तात्पर्यं नास्ति तदा भवितुं नार्हति। अतः एकस्मिन्नपि पदार्थे तात्पर्यवशात् अनेके अर्थाः अस्माभिरङ्गीक्रियते। यथा वयं मन्दिरं गच्छामः तत्र भगवतः विष्णोः मूर्तिं पश्यामः तदा तत्र वयं ब्रूमः त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। पश्यन्तु भवन्तः तत्र एकस्यैव भगवतः विष्णोः मूर्तिः दृश्यते। परञ्च तस्यां मूर्तौ अस्माभिः उच्यते त्वमेव माता, त्वमेव पिता, त्वमेव बन्धु, त्वमेव सखा, त्वमेव द्रविणं। तदा एकस्य मूर्तौ मातृ पितृ द्रविणस्य इतरेषामपि बोधः तात्पर्यवशात् भवति न वा? यदि कश्चित् स्त्री स्वकीयं पुत्रं गृहीत्वा कञ्चित् विद्यालयं गच्छति तदा
तत्र शिक्षकः प्रधानाध्यापकः पृच्छति अस्य पिता, सा माता वदति अहमेव पिता अहमेव माता। यतोहि स बालकः पितृविहीनो भवति, अतः तस्य माता ब्रूते अहमेव अस्य माता अहमेव अस्य पिता। तत्र यदि तादृशमेव तात्पर्यम् अस्ति तदा तात्पर्यवशात् एकया एव शक्त्या अनेकार्थस्य बोधः भवितुमर्हति। जघन्न वृत्तेर्लक्षणायाः आवश्यकता नास्ति इति अभिप्रायः। अतः मञ्जूषादिग्रन्थेषु शक्तेः भेदद्वयं स्वीकृतं, प्रसिद्धा शक्तिः अप्रसिद्धा शक्तिश्च। तो यया शक्तया प्रसिद्धस्य अर्थः बुध्यते सा शक्ति प्रसिद्धा शक्ति। आमन्द बुद्धि वेद्यत्वं प्रसिद्धत्वं। मंदोपि बालकः यया शक्तिया यदर्थं बोधयति सा शक्ति प्रसिद्धा शक्तिरस्ति। परञ्च यत्र विद्वान् एव विद्वज्जनाः एव अभिप्रायं जानन्ति सा प्रसिद्धा शक्ति। गंगापदेन तटोप्यर्थः इति विदुषा एव ज्ञायते, सामान्येन जनेन तादृशः अर्थः न ज्ञातुं शक्यते इति। अतः यत् आमन्द बुद्धि वेद्यत्वं तत् प्रसिद्धात्वं, यद् विद्वज्जन वेद्यत्वं तद् अप्रसिद्धात्वम् इति। परञ्च इदानीं विचारः क्रियते नागेशभट्टादिभिरपि मञ्जूषादिग्रन्थेष्वपि लक्षणायाः विषये क्वचित् प्रकारान्तेन साक्षात् नोक्त्वा प्रकारान्तरेण ब्रूते। तत्र शक्यतावच्छेदकारूपारूपा लक्षणा, शक्यतावच्छेदकारूपारूपा लक्षणा। शक्यतायाः अवच्छेदकस्य यत्र आरोपः सा लक्षणा इति। तदा कश्चित् एवं वदति, नागेशभट्टः साक्षात् स्वमुखेन तत्र लक्षणं स्वीकरोति, तत्र पुनः तत्रैव मञ्जूषायां। तदा अयम् अभिप्रायः, नागेशभट्टस्य अयम् अभिप्रायः अस्ति, ये जनाः लक्षणम् अङ्गीकुर्वन्ति तेषाम् अयम् अभिप्रायः शक्यतावच्छेदका रूपा लक्षणा इति। एतेन भवता एवं न वक्तव्यं यत् मया उच्यते। येन लक्षणा अङ्गीक्रियते तेषाम् अयम् अभिप्रायः अस्ति शक्यतावच्छेदका रूपा लक्षणा इति। शक्यताया अवच्छेदकस्य यत्र आरोपः क्रियते सा लक्षणा इति तेषाम् अभिप्रायः। पुनश्च एको यणच् इति सूत्रस्य प्रौढमनोरमायाम् अस्ति, प्रत्याहारबोधे तद्वाच्यवाच्ये निरूढा लक्षणा। अर्थात प्रत्याहार शब्देन यः अर्थः अस्माभिर्ज्ञायते स अर्थः स्वस्य वाच्यस्यापि बोधको भवति। यथा च एक प्रत्याहार पदेन इ उ रि लृ वर्ण चतुष्टयस्य बोधः वाच्यत्वेन अङ्गीक्रियते, पुनः तद्वाच्यः दीर्घादीनामपि बोधः। तत्र प्रत्याहार बोधे तद्वाच्यवाच्ये निरूढा लक्षणा इति प्रौढमनोरमायाम् उक्तं। तदा लक्षणा तु तत्र तेन उच्चार्यते एव। तदा तत्रापि समाधानं दीयते, निरूढा लक्षणा वस्तुतः शक्तिरेव। निरूढा लक्षणा लक्षणा नास्ति, वस्तुतः सा शक्तिरेव अस्ति। इत्थञ्च यदि वैयाकरणैः लक्षणानाङ्गीक्रियेत तदा शक्तेः भेदद्वयं प्रसिद्धा शक्ति अप्रसिद्धा शक्ति।
अविधेया शक्तिया यः अर्थः बुध्यते, शक्त्या वा यः अर्थः बुध्यते सा प्रसिद्धा एवं च लक्ष्यार्थः यया बुध्यते सा अप्रसिद्धा शक्ति इति मंजूषादि ग्रंथेषु वर्तते। इदानीं व्यञ्जनाविषये चर्चा क्रियते, यतोहि तिसॄणामपि तत्र वृत्तीनां संक्षेपतः व्याख्यानम् आवश्यकम्। तत्र ये नैयायिकाः सन्ति ते वदन्ति व्यञ्जना नावश्यकी, लक्षणायामेव तस्य अन्तर्भावः इति। परञ्च वयं वैयाकरणाः अन्ये च साहित्यिकाः व्यञ्जनाम् अङ्गीकुर्वन्त्येव। साहित्यग्रन्थेषु तु वाच्यार्थापेक्षया व्यङ्ग्यार्थस्य प्राधान्ये एव उत्तमत्वं काव्यस्य अङ्गीक्रियते। अतः साहित्यिकानां कृते तु व्यञ्जना हृदयमेव वर्तते। वैयाकरणाः ये सन्ति तेपि व्यञ्जनाम् अङ्गीकुर्वन्त्येव। तत्र भर्तृहरिणा अपि स्फोटस्य च व्यङ्ग्यता इत्युक्तं। तो व्यङ्ग्यता इति कथनेनैव व्यञ्जनाशक्तेः स्वीकारः आवश्यको भवति। अत्र व्यञ्जनाविषये चर्चा क्रियते, तदा उच्यते व्यञ्जनाविषये सिद्धान्त मंजूषादिग्रन्थे स्वपि वर्तते मुख्यार्थ बाध निरपेक्ष मुख्यार्थ संबद्धा संबद्ध साधारण प्रसिद्धा प्रसिद्धार्थ बोध विषयको वक्त्रादि प्रतिभाद्युद्बुद्ध उद्बुद्ध संस्कारो व्यञ्जनानाम इति। ये नैयायिकाः वदन्ति यद् व्यञ्जनायाः लक्षणायामेव अन्तर्भावः, ते एवं न जानन्ति यल्लक्षणायां तु मुख्यार्थस्य बाधः आवश्यकः। परञ्च व्यञ्जनायां मुख्यार्थस्य बाधः आवश्यकः नास्ति। अतएव उक्तं मुख्यार्थ बाध निरपेक्ष। मुख्यार्थस्य बाधः भवतु न वा भवतु अपेक्षा नास्ति इति। परञ्च लक्षणायां तु मुख्यार्थस्य बाधः आवश्यकः। तदा कथं व्यञ्जनायाः लक्षणायाम् अन्तर्भावः भवितुम् अर्हति। किञ्च लक्षणायां मुख्यार्थेन सम्बद्धः आवश्यकः। परञ्च व्यञ्जनायां मुख्यार्थेन सम्बद्धः आवश्यकः नास्ति। तदा कथं व्यञ्जनायाः लक्षणायाम् अन्तर्भावः भवितुमर्हति। प्रसिद्धा प्रसिद्धार्थ साधारणः। लक्षणायां तु अप्रसिद्धार्थः एव अङ्गीक्रियते। परञ्च व्यञ्जनायां प्रसिद्धार्थोऽपि अप्रसिद्धार्थोऽपि अर्थः ग्रहीतुं शक्यते। एवं च लक्षणायां वक्तुश्रोत्रो भेदात् अर्थभेदो न। परञ्च व्यञ्जनायां वक्तृश्रोत्रभेदाद् अर्थभेदः जायते। अतः तत्र व्यञ्जनायाः लक्षणायाम् आविर्भावः अन्तर्भावः भवितुं नार्हति। अतः ये नैयायिकाः वदन्ति यद्व्यञ्जनानाङ्गीकार्य व्यञ्जनायाः लक्षणायामेव अन्तर्भावः तेषाम् आवश्यकं नास्ति इति। इदानीं व्यञ्जनायाः विषये उदाहरणस्य यावन्ति उदाहरणानि वर्तन्ते तानि प्रायः उदाहरणानि साहित्यग्रन्थेषु प्रसिद्धानि वर्तन्ते। तेषामपि उदाहरणानां वैयाकरणादिग्रन्थेष्वपि तत्र अवतरणरूपेण उद्धरणरूपेण वर्तते। तत्र यथा उदाहरणं वर्तते गतोस्तमर्कः। अत्र वाक्ये पदत्रयं पदवाक्ये पदत्रयं गतः इति एकं पदम्, अस्तम् इति द्वितीयं पदम्,
अर्कः इति तृतीयं पदम्। अत्र गतोस्तमर्कः इत्यस्य वाच्यार्थो भवति सूर्यास्तो अभवत् इति। परञ्च अयं यः वाच्यार्थः स अत्र अभिप्रेतः नास्ति। यदा गुरुः अन्तेवासिनः ब्रूते गतोस्तमर्कः इति, तदा अन्तेवासिनः जानन्ति इदानीम् अध्ययनस्य कालः समाप्तिं गतः, संध्यावन्दनस्य कालः समुपागतः इति। अत्र हि मुख्यार्थस्य बाधं विना विशिष्टार्थस्य बोधः जातः। अतः व्यञ्जनायां मुख्यार्थस्य बाधः आवश्यकः नास्ति, परञ्च लक्षणायां मुख्यार्थस्य बाधः आवश्यकः अस्ति। एतदेव वाक्यं यदि कश्चित् नायकः नायिकां ब्रूते तदा तत्र वक्तृभेदात् श्रोतृभेदात् अन्यः अर्थः गम्यते। तयोः मेलनस्य समयः आगतः इति। परञ्च लक्षणायां तथा न भवति। वक्तृभेदात् श्रोतृभेदात् अर्थभेदः तथा भवितुं नार्हति। अतः लक्षणायां व्यञ्जनायाः अन्तर्भावः भवितुं नार्हति इति। इत्थञ्च साहित्यिकेषु ग्रन्थेषु यत् उदाहरणानि वर्तन्ते, यथा निःशेषश्च्युत स्तनतटम् इत्यादिकं, तस्मिन् हि उत्तमकाव्ये ध्वनिरूपेण यत् उत्तमकाव्यत्वं अङ्गीक्रियते तत्र अधमपदेन व्यज्यते। तदा यदि व्यञ्जना नाङ्गीक्रियेत तदा अस्य काव्यस्य यद् उत्तमत्वम् अस्माभिः अङ्गीक्रियते तद् भवितुं नार्हति इति। इत्थञ्च अनेकानि उदाहरणानि ग्रन्थेषु प्रदत्तानि वर्तन्ते। इदानीं च अन्ते संयोजकेन विशेषतः महाविद्यालयस्य प्राचार्यवर्येण श्रीमता मनोजकुमारमहोदयेन अयम् अवसरः कल्पितः। किञ्च संयोजकेन तत्र शिवानन्दशुक्लमहोदयेन अनेकधा मया सह सम्पर्कः साधितः। अन्ये च ये विद्वांसः श्रोतारः आगत्य मां श्रुतवन्तः, तेभ्यः सर्वेभ्यः अहं कार्तज्ञं ज्ञापयामि। कदाचित् एतादृशः पुनः अवसरः आगच्छति चेत् तदा नूनम् अयं जनः स्मर्तव्यो भवति। यतोहि इदानीं सर्वेपि वयं गृहे एव स्थित्वा कदाचित् यूट्यूब् माध्यमेन, कदाचित् अन्येन एतादृशेन आधुनिकेन उपकरणेन छात्रान् बोधयामः। कदाचित् विद्वत् सभा अपि भवति, तत्रापि चर्चा क्रियते। अनेन चर्चाव्याजेन शास्त्रस्य मननं स्मरणम् एवं च व्याख्यानम् अस्माभिः क्रियते। यतोहि शास्त्रे प्रोक्तं यद् ये विद्वांसः भवन्ति तेषां समयस्तु काव्यशास्त्रविनोदेन गच्छति। उक्तं हि काव्यशास्त्रविनोदेन कालो गच्छति धीमतां, व्यसनेन च मूर्खाणां निद्रया कलहेन च। अतः पुनः एकवारं सर्वेभ्यः कार्तज्ञम् उपस्थाय अहं स्वकीयं व्याख्यानम् अत्रैव परिसमापयामि। धन्यवादः।